शुभोदयं प्रसारमाध्यमस्य पाञ्चजन्यम् इति संस्कृतवार्ता कथनाय सर्वेभ्यः स्वागतं व्याहरामि। प्रवाचिका अहं नवीना अस्मि। भारत जातीय पताकायां त्रयः वर्णाः शक्तेः, शान्तेः, समृद्धेः च संकेताः। एतस्य केतनस्य रूपकर्ता तेलुगुभूमेः प्रियपुत्रः इति अस्माकं गर्वकारणम्। पिङ्गळि वेङ्कय्य महाभागः महान् स्वातन्त्र्यसमरयोधः। एषः आंध्र प्रदेशे कृष्णा जिलायां भट्लपेनुमर्रु ग्रामे तेलुगु ब्राह्मण कुटुंबे जनितवान्। एतस्य माता पितरौ वेंकटरत्नम्मा हनुमंतरायडु च। पिंगळि वेंकय्य महाभागः जपनीय भाषा, उर्दू भाषा, विविध तूल सस्यानां उत्पत्तिः अर्थात् कॉटन क्रॉप कल्टिवेशन एवं वज्र खननम अर्थात् डायमंड माइनिंग इति अनेकेषु क्षेत्रेषु पारंगतः आसीत्। एतस्य उन्नत विद्याभ्यासः मद्रपुरी राजधानी कलाशालायां अर्थात् मद्रास प्रेसिडेंसी कॉलेज इति प्रसिद्धायां विद्यासंस्थायां अभवत्। भूगर्भशास्त्रे एषः पट्टभद्रः अभवत्। अनन्तरं एषः आंग्लेय भारतसेनायां सैनिकः आसीत्। एकदा सर्वैः सैनिकैः आंग्लेय ध्वजः अभिवन्दितव्यः आसीत्। तदा एव एतस्य मनसि भारतस्य स्वराज्य चिह्नत्वेन एकां पताकां कल्पयितुं संकल्पः उत्पन्नः। अनन्तरं अखिल भारतीय कांग्रेस समूहस्य समावेशः आंध्रप्रदेशस्य विजयवाटिका नगर्याम् अभवत्। तदा पिंगळि वेंकय्य महाशयः पताकायाः मूलरूपकल्पनां गांधी महात्मने अदर्शयत्। इयमेव पताका अस्माकं स्वातन्त्र्यदिनस्य 20 दिनेभ्यः पूर्वं जातीय पताकत्वेन स्वीकृता अभवत्। किन्तु दौर्भाग्यवशात् पिंगळि वेंकय्य महाशयः सर्वैः विस्मृतः एव। न किञ्चन धनसाहाय्यं कोऽपि पुरस्कारः वा तेन प्राप्तः। एषः दैन्येन एव जीवितं यापितवान्। एतस्य स्मृत्यर्थं पत्रालयमुद्रा अपि आविष्कृता अभवत्। अनन्तरं भाग्यनगरे अर्थात् हैदराबाद् पट्टने तेलुगुजातेः आदर्शपुरुषाणां प्रतिमासु पिंगळि वेंकय्य महाशयस्य प्रतिमा अपि एन्टीआर् वर्येण स्थापिता अभवत्। विजयवाटिकानगर्याम् अपि आकाशवाणीकेन्द्रे एतस्य प्रतिमा वेंकय्यनायडुवर्येण आविष्कृता अभवत्। इदानीन्तनकाले एनं महान्तम् अस्मत्स्मरणपथं पुनः आनेतुं प्रधानमन्त्रिवर्यः नरेन्द्रमोदी महाभागः अस्माकं सामाजिकमाध्यमप्रदर्शनचित्रेषु अर्थात् सोशियल मीडिया डीपी तेषु त्रिवर्णपताकां प्रदर्शयितुं सूचितवान्। एतादृशान् महानुभावान् स्मृत्वा अस्माभिः वन्दे मातरम् इति प्रतिदिनं वक्तव्यं, न केवलम् एकदिनमात्रम् अर्थात् वन्डे मात्रम्। ननु नमस्कारः।